ओम नमः शिवाय स्वाहा। लकंडश्रयाय ओम नमः शिवाय स्वाहा। लकंडश्राय ओम नमः शिवाय लकंडश्राय ओम नमः शिवाय स्वाहा। संकृष्णाय ओम नमः शिवाय चंद्रधराय ओम नमः शिवाय बालिंकेश्वराय ओम नमः शिवाय कपिलेश्वराय ओम नमः शिवाय बुद्धेश्वराय ओम नमः शिवाय दक्षिणेश्वराय ओम नमः शिवाय पश्चिमेश्वराय नमः शिवाय शुक्रेश्वराय ओम नमः शिवाय हटकेश्वराय ओम नमः शिवाय बाणेश्वराय ओम नमः शिवाय बुद्धेश्वराय ओम नमः शिवाय सिद्धेश्वराय ओम कृष्णपरसकलिंगतेजो पार्वती ओम ऐं ह्रीं क्लीं चामुण्डाविं चण्डिकाय ओम ऐं ह्रीं क्लीं चामुण्डाविचे चण्डिकाय ओम ऐं ह्रीं क्लीं चामुण्डावि स्वाहा चण्डिकाय ओम ऐं ह्रीं क्लीं चामुण्डावि चण्डिकाय ओम राम ह्रीं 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 अखण्डदीपानुग्रहे अखण्डदीपानुग्रहे सत्यनारायणाय सदस्यकामधेनुनामधेनवे श्री ह्रीं दुर्गामाः दुर्गामाः ओम गणपतये स्वाहा ओम वरुणाय स्वाहा नवग्रहेभ्यो स्वाहा दशदेवालभ्यो स्वाहा ब्रह्मदेवताय स्वाहा भूर्भुवः अष्टाशमातृभ्यो अष्टाशमातृभ्यो नन्दाय दशदेवताय दशदेवताभ्यो भूर्भुवः स्वाहा असंहितादा भगवत्रान्द्रभन्नन्दे सद्गं भगवत्श्रेयदेव धन्नन्दन सर्वात्मदेभ्यो प्रपद्भ्यो भोसाय भगवस्य आनन्दाय सर्वसत्याय अग्निवर्णाभ्य अग्निवर्णाभ्य अग्निसहस्रभ्यो वरुणाय सहस्रभ्यमृत्यभ्यभ्यभ्य वरुणाय सहायं वरुणाय भूर्भुवः